गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। एकपञ्चाशः भाष्यभागः बृहदारण्यकोपनिषदि प्रथम अध्याये तृतीयब्राह्मणे प्रथममन्त्रः तदुपरि भाष्यञ्च विचार्यते। ये नूतनाः विद्यार्थिनः ते अवगच्छन्ति कुत्र द्रष्टव्यम् इति। तत्र भाष्यभागे तत्र भाष्ये चर्चा प्रवर्तते। तस्यां चर्चायाम् एकपञ्चाशः भाष्यभागः 50 इति संख्या 50 इति ಏನು ಹೇಳ್ತಾರೆ ತತ್ 50th ಎಂದು ಹೇಳಬೇಕಾದರೆ 50 50ನೇಯ 40 ಕ್ಕೆ 40 30 20 ಕ್ಕೆ 20 ಹಾಗೆ 20 इति 20th जानासि इति मन्ये। अस्तु। सो अत्र पूर्वपक्षी पृच्छति पूर्वपक्षी कः मीमांसकः। आदौ मीमांसकस्य सिद्धान्तं अवगच्छेम। मीमांसकाः ईश्वरः देवः नास्ति इति मन्यते। मन्त्रः एव देवः, वेदः एव कर्माणि उपदिशति। वेदः एव कर्माणि उपदिशति, वेदः एव नित्यः। ईश्वरः सृष्ट्यर्थम् अपेक्षितः, ज्ञानोपदेशाय ईश्वर अपेक्षितः। ईश्वरस्य आज्ञैव शासनं भवति, ईश्वरस्य शासनमेव कर्म भवति। तस्य कर्मफलं कः ददाति, ईश्वर ददाति इति वयं मन्यामहे। जगतः सृष्टिकर्ता ईश्वरः, शास्त्रोपदेशकः ईश्वरः। शास्त्रोपदेशकः इति अनुशासनं करोति, अनुशास्ति इत्युक्ते नियमं करोति। स नियमस्य कर्ता। प्रकृतौ प्रकृतेर्नियमाः, कर्मणां नियमाः, नीतिधर्मशास्त्रस्य नियमाः। नियमान् कः करोति, शासनानि ईश्वर एव करोति। तदा ईश्वरशासनं पालयामः चेत् पुण्यं, ईश्वरशासनं न कुर्मश्चेत्, न पालयामश्चेत् पापम्। एवं पुण्यपापफलं कः ददाति, ईश्वरः ददाति। अत एव ईश्वरस्य स्थानं कुत्र, ईश्वरस्य भूमिका इत्युक्ते हिस् रोल्। ईश्वरस्य भूमिका सृष्टिकरणे, धर्मबोधने, कर्मफलदाने। किन्तु मीमांसकाः सृष्टिरेव नास्ति इति मन्यन्ते। जगत् सदापि एवमेव अस्ति, अत एव सृष्टिर्नास्ति। ಇದು ನೋಡಿದ್ದರೆ ಅಂಶತಃ ते ನಾಸ್ತಿಕವತ್ ಭಾಂತಿ ಗೊತ್ತಾ. ಮೀಮಾಂಸಕರು ವೈದಿಕರು ಅರ್ಧ ನಾಸ್ತಿಕರು ಅನಿಸುತ್ತಾರೆ. ನೋಡಿದ ಆಶ್ಚರ್ಯ. ವೇದಾಶ್ರಿತ ಸಿದ್ಧಾಂತಃ ವೈದಿಕಾಃ ನಾಸ್ತಿಕವತ್ ಭಾಷಂತೆ. ಪಶ್ಯ ಅಲ್ಲವಾ, ಇದು ನಾಸ್ತಿಕ ಅಲ್ಲವಾ? ನಾವು ಬೌದ್ಧರ ನಾಸ್ತಿಕ, ಅವರ ನಾಸ್ತಿಕ, ನಮ್ಮ ಮೀಮಾಂಸಕರೇ ಅರ್ಧ ನಾಸ್ತಿಕರು. सो ईश्वर एव नास्ति। कुतः? जगत् सदा अस्ति। जगत् न केनचित् सृष्टं। तस्य वाक्यं जानासि, उक्तं मया पूर्वं। न कदाचित् अनीदृशं जगत् इति मीमांसकानां वचनं। न कदाचित् अनीदृशं जगत् ಅಂದರೆ ಈದೃಶಂ ಜಗತ್ ಯಥಾ ಅಸ್ತಿ. ಈದೃಶಂ ಮೀನ್ಸ್ ಯಥಾ ಜಗತ್ ಅಧುನಾ ಅಸ್ತಿ एवं न कदाचित् नासीत् मिण्टु सदा एवमेव अस्ति जगत् इत्यर्थः। न कदाचित् अनीदृशं जगत् इत्युक्ते यथा जगत् अधुना अस्ति तथैव सदापि अस्ति, न केनचित् सृष्टम्। ಅಂದರೆ प्रलयो नाम नास्ति। सर्वशास्त्रेषु प्रलयः अस्ति, मीमांसकाः नाङ्गीकुर्वन्ति। प्रलयश्चेत् प्रलयात् पुनः तस्य सृष्टिकर्ता कः? जगत् स्वयं नायाति। जगत् स्वयं आयाति इत्युक्ते जगत् जडं, तस्य चैतन्यं नास्ति।
तत्र नैयायिकाः अपि ईश्वरवादिनः, नैयायिकाः ईश्वरवादिनः। अत्र पश्य, सांख्याः अनीश्वरवादिनः, मीमांसकाः अनीश्वरवादिनः। पश्य, मीमांसकाः नास्तिकाः, सांख्याः नास्तिकाः, नैयायिकाः एव आस्तिकाः, ईश्वरवादिनः। पश्य, ಇಲ್ಲಿ ನೋಡಿದ್ದರೆ ಆಶ್ಚರ್ಯ, ನೈಯಾಯಿಕರೇ ಬೆಟರ್. मीमांसकाः अनीश्वरवादिनः सांख्यवत्. बौद्धाः सांख्यानाम् अनुयायिनः एव, सांख्येभ्यः एव शिक्षित्वा अनीश्वरत्वं मन्यन्ते. अस्तु, सो वैदिकाः, वैदिका इत्युक्ते न तु सर्वे वयमपि वैदिकाः, अत एव मीमांसकाः अर्धवैदिकाः अर्धनास्तिकाः. निजवादवैदिकाः अद्वैतिनः एव, पूर्णवैदिकाः अद्वैतिनः एव अल्लवे. पूर्णवैदिकाः व्यावहारिकदृष्ट्या एंड पारमार्थिकदृष्ट्या. अत्र पश्य, सो जगत् जगतः जगत् न सृष्टं सदापि एवमेव भवति इति मीमांसकाः मन्यन्ते. अत एव ईश्वरः अनपेक्षितः. देन् शासनं करोति धर्माधर्मरूपनियमः. धर्म एवं कृते चेत् धर्मः उत्पद्यते, पुण्यम् उत्पद्यते. एवं कृते अस्य कर्मणः फलमिदम्, अस्य कर्मणः फलमिति. एवं नियमकर्ता कः? प्रकृतौ यो नियमः अस्ति, नियमकर्ता कः? ते प्रकृतिनियमं नाङ्गीकुर्वन्ति. ते वेदः एव स्वतः सिद्धः इति मन्यन्ते. वेदः एव स्वतः सिद्धः, वेदः एव स्वतः सिद्धः. वेदः कर्मफलरूप नियमः प्रकृतौ अस्ति. अस्य कर्मणः इदं फलम् इति वेदः उपदिशति. यज्ञादि कर्माणि यानि सन्ति, कर्माणि स्वयमेव फलम् उत्पादयन्ति. अत्र पश्य, जगदस्ति, वेदः अस्ति, कर्माणि सन्ति. वेदः जगत् कर्माणि एतत्त्रयमेव अस्ति. जगत् यथावदस्ति नित्यमस्ति, वेदः नित्यमस्ति, कर्माणि स्वयमेव फलं जनयन्ति. एतत् मीमांसकानां पक्षः. त्रयो विषयाः अङ्गीकुर्वन्ति. इङ्कष्टे वयं मन्यामहे जगत् प्रलयः अस्ति. प्रलयः कथमस्ति? कथमस्ति इत्युक्ते यथा सुषुप्तौ जगन्नास्ति तथैव जगत् कालान्तरेण भविष्यति. जगतः अभावः चिन्तयितुं शक्यते न वा? सुषुप्तौ जगदभावो अस्ति. जागृति जगदस्ति, सुषुप्तौ जगन्नास्ति. सो जगदभावः अनुभवसिद्ध एव. तथैव प्रलयः. यथा सुषुप्तौ जगन्नास्ति, सुषुप्तिमेव सम्पूर्णजगतः अभावं पश्यामः. सम्पूर्णजगतः अभावं तत् प्रलयो भवति. सम्पूर्णजगतः अभावं पश्यति चेत् प्रलयो भवति. वैयक्तिकं पश्यति चेत् निद्रा मात्रं भवति. अहमेव निद्रामि इत्युक्ते कुत्र निद्रामि? जगति निद्रामि. किन्तु सुषुप्ति अनुभवदृष्ट्या न केवलम् अहं निद्रामि, निखिलमपि जगन्नास्ति. निखिलमपि जगन्नास्ति सुषुप्तौ. तदा अव्यक्तः जगन्नास्ति इति ज्ञायते. तत एव ततः जगदाविर्भवति. तर्हि जगदभावः, अभावात् जगत् पुनः कः आविर्भावयति? कश्चन अपेक्षितः, सः चैतन्यमात्रो भवेत्. स चैतन्यमात्रः जगतः आविर्भावसमर्थः स ईश्वरः. नो चेत् कथम् आविर्भवति? नो, जगत् स्वयम् यदि जगत् प्रलयं नाङ्गीकुर्वन्ति, यदि प्रलयम् अङ्गीकरोति चेत्, नैयायिकाः सांख्याः प्रलयम् अङ्गीकुर्वन्ति. सांख्याः पश्य, नास्तिकाः वैदिकाः समानाः. सृष्टिप्रलयौ नस्तः इति मन्यन्ते नास्तिकाः वैदिकाः. पश्य, वैदिकानां नास्तिकैः समानत्वमस्ति. वैदिकानां मीमांसकानां नास्तिकैः समानत्वमस्ति. आश्चर्यं. किन्तु सांख्याः सृष्टिप्रलयौ स्तः इति अङ्गीकुर्वन्ति. किन्तु प्रलयात् जगत् कथम् आविर्भवति? तत् आविर्भावकः ईश्वरो नास्ति इति मन्यन्ते. तर्हि जगत् कथम् आविर्भवति? स्वयमेव आविर्भवति. ಅಂದರೆ अत्र
जगत् प्रलयः एव नास्ति इति केचन मन्यन्ते। प्रलयः अस्ति, प्रलयः सृष्टिः जगतः प्रलयः सृष्टिः अस्ति इति ये मन्यन्ते तेषां पक्षे जगत् कथम् आविर्भवति? उभयपक्षतः जगत् स्वयम् आविर्भवेत् अथवा तस्य आविर्भावकः कश्चन चैतन्यपुरुषो भवेत्। उभयमेव, उभयं विहाय तृतीयं नास्ति। जगत् स्वयम् आविर्भवति इत्युक्ते जगत् जडं, पंचभूतानि जडानि कथं स्वयम् आविर्भवन्ति? प्रकृतिः सृजति इत्युक्ते प्रकृतिरपि जडा एव। प्रकृति कः? प्रकृति का? पंचभूतानां समष्टिरूपम्, एकीकृतरूपमेव। एकीकृतम् इति एकाकाररूपं। पंचभूताः विकीर्णाः सन्ति, व्याकृताः सन्ति। अव्याकृतरूपम्, अव्याकृतम् इत्युक्ते विविधरूपेण अपरिणताः एकीभूताः पिण्डवत् एकीरूपाः। पिण्डवत् पिण्डवत् एकीभूतरूपं प्रकृतेः, प्रकृतेः पिण्डवत् एकीभूतरूपं मूलप्रकृतिरुच्यते। विविध विविध आकाररूपेण न परिणता प्रकृति। तर्हि प्रकृतिः जडा। कुतः? जगद्दृश्यते जडमिति। जड़ जगत कथं स्वयं आविर्भवति? आविर्भवति चेतसी नो जगतः स्वभावश्चेत् प्रकृति अग्निः ज्वलति चेत्, अग्निः दहति चेत् सदा दहेत्। कदाचित् दहति कदाचित् न दहति इति अग्नेः स्वभावो न भवति। प्रकृतेः स्वभावः एवं भवति। यस् प्रकृते यस् स्वभावः स स्वभावः सदा भवति। यदि प्रकृति स्वयं आविर्भवति चेत जगद्रूपेण सदा जगद् भवेत्। कदाचित् प्रलयः कदाचित् आविर्भावः तथा न भवति। तथा चेतनपुरुषस्यैव तादृश विचारो भवति। चेतनपुरुषः एव सम्यक् विचार्य संकल्पं कृत्वा ईक्षित्वा, ईक्षित्वा इत्युक्ते विचार्य संकल्पं कृत्वा कदाचित् सृजति कदाचित् लयं करोति। कदाचित् सृष्टिः कदाचित् लयः, लयं कः करोति? चैतन्यपुरुष एव संकल्पं कृत्वा करोति। संकल्पसामर्थ्यं चैतन्यपुरुषस्यैव भवति। संकल्पसामर्थ्यं चैतन्यपुरुषस्य भवति, जडप्रकृतेः न भवति। कुतः? जडप्रकृतेः स्वभावः सदा एकविधो एव भवति। सदा एकविध भवति इत्युक्ते सदा सृष्टिर्भवेत् अथवा सदा प्रलयो वा भवेत्। पश्य, सदा सृष्टिर्वा भवेत् सदा प्रलयो वा भवेत्, किन्तु कदाचित् सृष्टिः कदाचित् प्रलयः तथा न भवति। अवगतम्? अतएव जडप्रकृतिः स्वयं स्रष्टुं न शक्नोति। किन्तु आदौ प्रलयः अस्ति न वा? प्रलयः अस्ति चेत् सुषुप्तौ पश्चात् यथा प्रलयः अस्ति, जगत् प्रलीनं जगत् पुनराविर्भवति। जगतः आदौ प्रलयम् अङ्गीकर्तव्यम्। प्रलयम् अङ्गीकृतं चेत् तस्य आविर्भावकः, तस्य उत्पादकः कः अपेक्षितः? यो उत्पादयति इक जगद्दृश्यते। दृश्यते चेत् उत्पन्नमस्ति, उत्पन्नं चेत् उत्पादकः कश्चन भवेत्। ईश्वरसिद्धिर्भवति। एवं किल? किन्तु ये जडमीमांसकाः, अत एव जडमीमांसकाः इच्छति नास्तिकवत् भाषन्ते इति। वेदान्ते मीमांसकाः निन्द्यन्ते, बहु निन्द्यन्ते जडमीमांसकाः इति, नास्तिकवत् भाषन्ते इति। किन्तु ಇಂಡಾಲಜಿಸ್ಟ್ಗಳು ವೈದಿಕರನ್ನು ಪ್ರಸಿದ್ಧಗೊಳಿಸಿ ಅದೇ ನಿಜವಾದ ವೇದಾಂತ ದೇ ಟ್ರೈ ಟು ಪ್ರೆಸೆಂಟ್. ಈಗ ನಮ್ಮ ಇಂಟೆಲೆಕ್ಚುವಲ್ಸು ಯೂನಿವರ್ಸಿಟಿಗಳಲ್ಲೂ ಅಕಾಡೆಮಿ ಎಲ್ಲ ವೈದಿಕಾಸ್ ಅಂದರೆ ಹೀಗೆ ಅಂತ ಹೇಳ್ತಾರೆ. ಹಿಂದೂಗಳು ಹೇಗೇನೆ ಜಡ ಫೆಲ್ಲೋಸೆ ಹಾಗೆ ಪ್ರೆಸೆಂಟ್ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಐ ಟಾಕ್ ಟು ಒನ್ ಲೇಡಿ, ಏನದು ಈ ಯೂನಿವರ್ಸಿಟಿಯಲ್ಲಿ ಉಷಾ, ನಿನ್ಗೆ ಗೊತ್ತನ್ನಿಸುತ್ತದೆ ಉಷಾ, ದಟ್ ಅವಳು ಅದೇ ಹೇಳ್ತಾರೆ. ಬಟ್ ಸಿ ವಿ ಬಿಲೀವ್ ದಟ್ ವೇದ ಈಸ್ ಎಟರ್ನಲ್ ಆ್ಯಂಡ್ ಸೃಷ್ಟಿ ಇಲ್ಲ. ಐ ಸೇ ದಟ್ ಇಸ್ ಮೀಮಾಂಸಕಾನಾಂ ಪಕ್ಷ. ಸರ್ವೇಪಿ ವೈದಿಕಾಃ ನಾಂಗೀಕುರ್ವಂತಿ. ವೇದೇಶು ಅನ್ಯತಮಃ, ವೈದಿಕೇಶು ಏಕದೇಶಿನಃ ಏವ ಪೂರ್ವಮೀಮಾಂಸಕಾಃ. पूर्वमीमांसकाः एव सर्ववैदिकाः न भवन्ति. वैदिकेषु वयम् अद्वैतिनोपि वैदिकाः,
वैदिकेषु ते एकदेशिनः। वैदिकेषु पूर्वमीमांसकाः आर्यसमाजिनः उभावपि एकदेशिनः एव, सार्वदेशिकाः न भवन्ति। अत एव सार्वदेशिकस्तु अद्वैतिनः एव। अत एव कर्मकाण्डम् अङ्गीकुर्वन्ति। व्यावहारिकदृष्टि, पारमार्थिकदृष्टि, ईश्वरं, जगत्, सृष्टि, अन्ततो गत्वा ब्रह्ममात्रम्, एतत् सर्वं पूर्णतया वैदिकाः एव, अद्वैतिनः एव वैदिकाः भवन्ति। अस्तु, प्रलयम् अङ्गीकरोति चेत् सृष्टिरपेक्षिता। आदौ प्रलयं सृष्टिः अङ्गीकरोति चेत् तस्य उत्पादकः अपेक्षितः, ईश्वरसिद्धिर्भवति। अनन्तरं तत्र जगत् सृष्टिविषयं ज्ञानमपेक्षितं। सृष्टिः केन नियमेन प्रवर्तते? सृष्टौ विद्यमानाः जीवाः कथमुत्पन्नाः? जीवाः कथमुत्पन्नाः? प्रकृतिनियमेन जीवाः उत्पद्यन्ते। सर्वेपि जीवाः एकविधा न भवन्ति। जीवानां वैविध्यमस्ति, तेषाणाम् अनुभवाः विविधाः सन्ति। तर्हि केन प्रमाणेन, केन नियमेन एते विविधरूपाः जीवाः सन्ति, तेषाम् अनुभवाः विविधाः, कर्माणि विविधानि सन्ति। एतेषां नियमः अपेक्षितः कश्चन। कस्य कर्मणः फलम् कस्य कर्मणः किं फलं भवति? एतत् ज्ञानं कः ददाति? प्रकृतौ अत्र नियमं कः करोति? प्रकृतौ नियमं कः करोति? इति नियमस्य ज्ञानं, प्रकृतौ पुण्यपापयोः ज्ञानम्, अस्य कर्मणः इदं फलं भवति, अस्य कर्मणः इदं फलं भवति इति एतत् ज्ञानं कः ददाति? प्रपञ्चस्य नियमं कः उपदिशति? यो उपदिशति स एव परमात्मा, यदुपदिशति स एव वेदः। तदुपदेशः वेदः उच्यते। उपदेशः वेदः, उपदेशकः स एव सृष्टिकर्ता। सृष्टिकर्ता एव सृष्टिविषयं नियमं जानाति। सृष्टिकर्ता एव सृष्टेः नियमं जानाति। स नियमस्य ज्ञानं वेदज्ञानम्। एवं किल? सृष्टेः नियमस्य ज्ञानं वेदज्ञानं। तद् आचरति चेत् तत् आचरति चेत् नियमं तस्य फलं दद्यात्। कः फलं ददाति? ईश्वर एव फलं ददाति। अत एव ईश्वरस्य त्रीणि कर्माणि सिद्ध्यन्ति। ईश्वरः सृष्टिकर्ता भवति, वेदज्ञानस्य उपदेशको भवति। वेदज्ञानं सः कथं जानाति? स ज्ञानं नित्यम्। ईश्वरः नित्यः, तस्य ज्ञानमपि नित्यम्। ईश्वरस्य ज्ञानमेव नित्यम्। ईश्वरः यथा नित्यसिद्धः, स्वतःसिद्धः, ज्ञानमपि स्वतःसिद्धमेव। अत एव अस्माभिरुच्यते वेदः स्वतःसिद्धः। वेदः न केनचित् निर्मितः। वेद इत्युक्ते ज्ञानं। वेदज्ञानम् ईश्वरे अस्ति। यथा ईश्वरः स्वतःसिद्धः, ईश्वरस्य ज्ञानमपि स्वतःसिद्धमेव। अस्माकम् उपदिशति, जीवेभ्यः उपदिशति, अस्मभ्यम् उपदिशति। अत एव ईश्वरः नित्यसिद्धः, तस्य ज्ञानम् अस्माकम् उपदेशो भवति। तत् ईश्वरज्ञानं विज्ञाय जीवः स्वस्व परिस्थिति अनुगुण्येन, अपेक्षानुगुण्येन, अकार्डिंग टू हिज नीड, नीड अंद्रे स्वस्व अपेक्षानुगुण्येन, नीड इत्युक्ते अपेक्षा, स्वस्व अपेक्षानुगुण्येन तत्तत् ज्ञानं सम्प्राप्य कर्माण्याचरति। कर्माणि शारीरिक वाचिक मानसिक कर्माणि। शारीरिक वाचिक मानसिक कर्मणां फलं कः ददाति? मीमांसकाः मन्यन्ते प्रकृतिरेव ददाति, कर्मैव ददाति। कर्मस्तु जडं। कथं जडकर्म स्वयं फलं ददाति? तत्र ओके, मीमांसकाः मन्यन्ते प्रकृतिरेव स्वयं फलं ददाति। प्रकृति स्वयं ददाति चेत् तत्र पश्य, कर्म यदा भवति फलं तक्षणमेव उत्पद्येत। अधुना कर्म क्रियते, फलं कदाचित् अनन्तरकाले भवति। अधुना कृतस्य कर्मणः फलम् अनन्तरकाले कः स्मरति? तत्र चेतनपुरुषः अपेक्षितः, स एव कर्मफलं दातुं समर्थः। कर्मफलदाता नास्ति चेत्, जडप्रकृतिरेव फलं ददाति चेत् तक्षणं फलं ददाति।
अनुपदमेव यदा कर्म क्रियते तक्षणमेव पुण्यं वा पापं वा जायेत, किन्तु तक्षणमेव फलं न भवति। अधुना कृतस्य कर्मणः कदाचित् कालान्तरे फलं भवति। कालान्तरे कथं जडप्रकृतिः स्मरति? अत एव चेतनपुरुषः कर्मफलदाता अपेक्षितः। अवगतम्? अत एव अद्वैतिनः ईश्वरम् अङ्गीकुर्वन्ति चेतनपुरुषं। सृष्टेः जगतः उत्पादकः, जगतः पालनाय ज्ञानवान् सर्वज्ञः। सृष्टिज्ञानवान् सर्वज्ञः, तत् अन्यस्मै उपदिशति, अत एव आदिगुरुः सः सर्वज्ञः, तस्य सर्वज्ञानमेव वेदः। स एव आदिगुरुः, बिकास् स एव उपदिशति सम्प्रदायेन। स एव आदिगुरुः ब्रह्मदेवाय उपदिशति, ब्रह्मदेवः सप्तऋषिभ्यः उपदिशति, सप्तऋषयः अन्येभ्यः उपदिशन्ति। स एव आदिगुरुः, मूलगुरुः, जगद्गुरुः, ईश्वर एव जगद्गुरुः। कर्मफलदाता च स एव। अत एव ईश्वरः सर्वज्ञः, सृष्टिकर्ता, सर्वव्यापकः। कथं? जगतः पूर्वं स एक एव आसीत्, एक एव सर्वव्यापकः अनन्तः, तस्मिन्नेव जगदाविर्भूतम्। अत एव स सर्वव्यापकः, सर्वशक्तिमान्। कुतः? सर्वमपि जगत् स्वयमेव कर्तुं समर्थः, सर्वमपि जगत् स्वाधीने तिष्ठति, सर्वमपि जगत् स्वाधीने तिष्ठति। अत एव सर्वशक्तिमान्, सर्वव्यापकः। कुतः इत्युक्ते जगत् कुत्र सृजति? ईश्वरः कश्चित् मनुष्यविशेषः आकारविशेषो भवति किं? पूर्वं स्वयमेव सर्वं, जगतः पूर्वं, सृष्टेः पूर्वं स्वयमेव सर्वम् आसीत्। आत्मतः एव यथा सुवर्णात् आभरणं जायते चेत् जातम् आभरणं सुवर्णे एव तिष्ठति, सुवर्णात् बहिर्न गच्छति। तत एव ईश्वरात् जातं जगत् ईश्वरात् बहिर्न तिष्ठति। बहिर्नाम नास्त्येव, बहिः कुत्र? देशकालौ एव ईश्वरात् सृष्टौ, देशकालौ एव ईश्वरात् सृष्टौ। अत एव देशः ईश्वरे वर्तते, कालः ईश्वरे वर्तते, जगच्च ईश्वरे वर्तते। ईश्वरात् बहिर्नाम तथा बहिरिति बुद्धिरेव नास्ति, अन्तर्बहिरिति देशबुद्धिरेव, देशविशेषबुद्धिः। अत एव सर्वोपि आकाशः ईश्वरे तिष्ठति, सर्वोपि कालः ईश्वरे तिष्ठति, सर्वमपि जगत् ईश्वरे तिष्ठति। अत एव ईश्वरः सर्वव्यापकः। व्यापकः इत्युक्ते समस्तस्य जगतः आधारभूतः। यथा सर्वेषाम् आभरणानाम् आधारं सुवर्णं, सर्वेषाम् आभरणानाम् आधारं सुवर्णमेव, तथा सुवर्ण आधारे एव सर्वाणि आभरणानि उत्पद्यन्ते। तथैव सर्वमपि जगत् ईश्वरस्य आधारे एव उत्पद्यते। ईश्वरस्य अस्तित्वात् बहिः न तिष्ठति, ईश्वरस्य सद्भावात्। सद्भावः इत्युक्ते अस्तित्वम्। ईश्वरस्य अस्तित्वात् कुतः? अस्तित्वं तु ईश्वरस्यैव। अत एव ईश्वरः सर्वव्यापकः, सर्वज्ञः, सर्वशक्तिमान्। ईश्वर अस्तित्वमस्ति खलु। अयम् अद्वैतिनां पक्षः। ಇದು ಹೇಳಲ್ಲ ಇಂಡಾಲಜಿಸ್ಟ್ ಏನು ಹೇಳ್ತಾರೆ ಗೊತ್ತಾ? ಇಂಡಿಯಾಕಿ ವೇದವೇ ಬೇಸಿಸ್. ವೇದ ಅಂದರೆ ಮೀಮಾಂಸಕರೇ. ಮೀಮಾಂಸಕರಂದರೆ ಅವ್ರು ಹೀಗೆ ಹೇಳ್ತಾರೆ, ಜಡ ಫೆಲೋ. ಅದರಿಂದ ಓನ್ಲಿ ವಾಟ್ ಇಂಡಿಯಾ ನೀಡ್ಸ್ ಅರ್ಜೆಂಟ್ಲಿ ಈಸ್ ಕ್ರಿಸ್ಟಿಯಾನಿಟಿ ಆ್ಯಂಡ್ ಜೀಸಸ್ ಅಂತ ಹೀಗೆ ಮಾಡಿಬಿಟ್ರು. ಇಂಡಾಲಜಿಸ್ಟ್ ಹೀಗೆ ಮಾತಾಡ್ತಾರೆ. ಯು ಸಿ ದಮ್ ಆಲ್ ಇಂಡಾಲಜಿಸ್ಟ್ ಫಿಲ್ಡ್ ವಿತ್ ಓನ್ಲಿ ಪೂರ್ವ ಮೀಮಾಂಸಕಾಸ್. ಹೀಗೆ ಮಾತಾಡ್ತಾರೆ. ಅವ್ರು ಏನು ಹೇಳ್ತಾರೆ ಗೊತ್ತಾ? ಪೂರ್ವಮೀಮಾಂಸಕ ಮೊದಲಿದ್ದರು, ಅನಂತರ ಕಾಲದಲ್ಲಿ ಅದ್ವೈತಿಗಳು ಲೇಟೆಸ್ಟ್ ಬಂದರು. ಅದ್ವೈತಿಗಳು ಓನ್ಲಿ ಮೋರ್ ಬುದ್ಧಿಸಮ್ನಿಂದ ಅಡಾಪ್ಟ್ ಮಾಡಿದ್ದಾರೆ ಅದ್ವೈತ. ಅದ್ವೈತ ಇಸ್ ಬಾರೋಡ್ ಫ್ರಮ್, ಅಂದರೆ ಬೌದ್ಧಾತ್ ಗೃಹೀತಂ ಅದ್ವೈತಂ. ಶಂಕರ ಗೌಡಪಾದಾದಯ ಬೌದ್ಧಾಃ ಏವ ಆಸನ್, ಬೌದ್ಧಾತ್ ಅದ್ವೈತಂ ಗೃಹೀತಂ, ತತಃ ಪೂರ್ವಂ ಅದ್ವೈತಂ ನಾಸೀದೇವ. ಪಶ್ಯ, पूर्वं हिंदू धर्मस्तु पूर्वमीमांसकः एव, ते एव वैदिकाः. अत एव दिस इज द पिक्चर इंडालजिस्ट आर गिविंग टू अवर पीपल. ನಮ್ಮ ಆಲ್ ಯೂನಿವರ್ಸಿಟೀಸ್ ಹೀಗೆ ಮಾತಾಡ್ತಾರೆ. ಯು ಟಾಕ್ ಟು ಪೀಪಲ್, ಸಮ್ ಆಫ್ ದ ಇಂಟೆಲೆಕ್ಚುವಲ್ಸ್, ಕಥಂ ತೇ ಚಿಂತಯಂತಿ, ಕಥಂ ತೇ ಉಪದಿಶಂತಿ.
सो अत एव मीमांसकाः मन्यन्ते ब्रह्म नास्ति। तर्हि देवाः कुत्र? देवाः अपि न सन्ति। अत एव अत्र मन्यते ब्रह्मदृष्टिरेव केवला नास्ति। ब्रह्म देवता दृष्टिरस्ति, पितृदृष्टिरस्ति। ब्राह्मणे पितृदृष्टिः, श्राद्धेषु यज्ञेषु ब्रह्मदृष्टिरस्ति। अग्नौ ब्रह्मदृष्टिः तावदेव, अग्नौ देवतादृष्टिः तावदेव। अग्नौ देवता, अग्निः देवानां मुखमिति मन्यन्ते। अग्नौ देवानां मुखत्वदृष्टिरस्ति। देवाः कुत्र? मन्त्रः एव देवः। इन्द्राय स्वाहा, इन्द्राय शब्द एव देवः। इन्द्रशब्द एव इन्द्रदेवः। इन्द्रदेवो नास्त्येव। वेदः एव नित्यः, वेदः एव नित्यः, इन्द्रशब्दः एव देवः। इन्द्रशब्द एव देवः। पश्य, इन्द्रादिशब्दाः एव देवाः। तत्र इन्द्रशब्दस्य पर्यायपदानि सन्ति अल्लवे? इन्द्रशब्दस्य पर्यायपदानि सन्ति चेत् कति इन्द्राः भवन्ति? पर्यायपदಗಳು ಏನು ಹೇಳ್ತಾರೋ ನ ಸ್ಮರಾಮಿ ಅಹಂ. ಏಕೆಂದರೆ मीमांसाशास्त्रम् एवं विस्तरेण एवं सूक्ष्मतया न पठितं मया अत एव मीमांसकः पृष्टव्याः। अस्ति चेत् कश्चन मीमांसपण्डितः त्वं जानासि चेत् तं पृच्छ। यदि मन्त्रमात्रं वेदः, मन्त्रमात्रं देवश्चेत्, इन्द्रशब्दः एव इन्द्रदेवश्चेत्, इन्द्रादयो इन्द्रवरुण अग्न्यादयः, अग्निशब्दस्य वह्निशब्दोऽपि अस्ति। अग्निशब्दः अस्ति, वह्निशब्दः अस्ति। तर्हि अग्निदेवौ उभौ स्तः किम्? अथवा एकस्यैव नामान्तरं चेत्, एकस्यैव नामद्वयं चेत् तर्हि नाम एव देवो न भवति अल्लवे? नामाद अतिरिक्तो देवो भवेत्। ಇದಕ್ಕೆ ಏನು ಹೇಳ್ತಾರೆ ಮೀಮಾಂಸಕಃ? ಪೃಷ್ಟವ್ಯಾಹ. ಅವರೆಲ್ಲ ಕಲ್ಪಿತ, ನಮಗೆ ಯಾಕೆ ಅದೆಲ್ಲ, ಅದರಿಂದ ಯಾರು ಇಂಟ್ರೆಸ್ಟ್ ತಗೊಂಡಿಲ್ಲ. किन्तु वयं देवस्य अस्तित्वं देवताधिकरणे अस्ति। कदाचित् देवताधिकरणमपि पठिष्यामः। देवताधिकरणं ब्रह्मसूत्रे ಅದು ಪ್ರಾಸಂಗಿಕಂ. ಶಂಕರಾಚಾರ್ಯರು ಹೇಳ್ತಾರೆ ಅದು ಔಟ್ ಆಫ್ ಕಾಂಟೆಕ್ಸ್ಟ್. ಅದು ಆ ಕಾಂಟೆಕ್ಸ್ಟ್ನಲ್ಲಿ ಅದಲ್ಲ. ಅದು ಮಧ್ಯದಲ್ಲಿ ಏನೋ ಒಂದು ಸಪರೇಟ್ ಟಾಪಿಕ್ ಬಂತು, ಮಧ್ಯದಲ್ಲಿ ಚರ್ಚೆ ಮಾಡಿದ್ದಾರೆ. ಪ್ರಾಸಂಗಿಕ ಚರ್ಚಾ ಏವ, ಅದು ಬ್ರಹ್ಮಸೂತ್ರಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಿದ್ದಲ್ಲ. ಅದರಿಂದ ಅದು ಪ್ರಾಸಂಗಿಕವಾಗುವುದರಿಂದ ನಮಗೆ ಅರ್ಥವಾಗ್ತದೆ, ನೇರಾಗಿ ಓದಬಹುದು. ಅದು ಸ್ವಲ್ಪ ದೊಡ್ಡ ಅಧಿಕರಣ. ಅಟ್ಲೀಸ್ಟ್ ಸಂಕ್ಷೇಪವಾಗಿ ಓದಿಬಿಡೋಣ. ಸಂಕ್ಷೇಪೇಣ ಪಠಿಷ್ಯಾಮಃ. ಅನಂತರಂ ಬ್ರಹ್ಮಸೂತ್ರ ಭಾಷ್ಯ ಅಧ್ಯಯನ ಕಾಲೇ ವಿಸ್ತರೇಣ ಪಠಿಷ್ಯಾಮಃ. ಸಂಕ್ಷೇಪ ಸಾರಭೂತಂ ವಾ ಕದಾಚಿತ್ ಪಠಿಷ್ಯಾಮಃ. ಯಾವದಾಗ್ತದೆ ನೋಡೋಣ. ಸೊ ಅತ್ರ ಮೀಮಾಂಸಕಃ ಬ್ರೂತೆ ಆಕ್ಷಿಪತಿ ಬ್ರಹ್ಮದೃಷ್ಟಿರೇವ ಕೇವಲ ನಾಸ್ತಿ ಬ್ರಹ್ಮ ಇತಿ ಚೇತ್. ಅತ್ರ ಪಶ್ಯ ಬೃಹದಾರಣ್ಯಕ ಭಾಷ್ಯೆ ಸ್ವಕೀಯ ಪಕ್ಷಂ ಪೂರ್ವಪಕ್ಷಿ ಸಂಕ್ಷೇಪೇಣ ಉಕ್ತ್ವಾ ಸಂಕ್ಷೇಪೇಣ ಲಘುವಾಕ್ಯೇನ ಸ್ವಾಭಿಪ್ರಾಯಮುಕ್ತ್ವಾ ಸ್ವ ಆಕ್ಷೇಪಂ ಉಕ್ತ್ವಾ ತಸ್ಯೈವ ವಿಪುಲೀಕರೋತಿ ಉತ್ತರಸ್ಮಿನ್ ವಾಕ್ಯೇಷು. ಪಶ್ಯ, ಸ್ವಕೀಯ ಆಕ್ಷೇಪಂ उत्तरस्मिन् वाक्ये विशदीकरोति, विपुलीकरोति, विस्तरेण ब्रूते, विस्तरीकरोति। एतेन प्रतिमा ब्राह्मणादिषु विष्णुवादिदेवपित्रादिदृष्टीनां तुल्यता। एतेन किं भवति? प्रतिमा ब्राह्मणादिषु, प्रतिमायां विष्णुबुद्धिः, ब्राह्मणादिषु पितृदृष्टिः, पित्रादिदृष्टिः, दृष्टीनां तुल्यता। ब्रह्मदृष्टिरेवास्ति, ब्रह्म नास्ति। ब्रह्म इत्युक्ते हिरण्यगर्भः। ब्रह्म नास्ति, ब्रह्मदृष्टिरेवास्ति। तथैव प्रजापतिदृष्टिरस्ति, प्रजापति नास्ति। तथैव प्रतिमायां विष्णुदृष्टिरस्ति, विष्णुर्नास्ति। पितृषु ब्राह्मणेषु पितृदृष्टिरस्ति, पितरः न सन्ति इति तुल्यता समत्वं मन्यते। एतद् मीमांसकानां पक्षः। एतान् मीमांसकान् अनुसृत्य आर्यसमाजिनोपि तथैव मन्यन्ते। सिद्धान्ती ब्रूते न ऋगादिषु पृथिव्यादिदृष्टिदर्शनात्। अत्र
तत्र कुत्रचिदस्ति ऋग्मन्त्रे पृथिवीदृष्टिः इदु छान्दोग्ये अस्ति साममन्त्रे किमपि देवतादृष्टिः अन्ते आकाश स्वर्ग सि पृथिवी अन्तरिक्षं किमुच्यते पृथिवी अन्तरिक्षं स्वर्गः पृथिवी अन्तरिक्षम् इत्यादि दृष्टिः ऋङ्मन्त्रे पृथिवी दृष्टिः उपदिशति भाष्यकारः ब्रूते ऋगादिषु पृथिव्यादिदृष्टिदर्शनात् अंद्रे ऋगादिषु पृथिवी दृष्टि इत्युक्ते पृथिवी अस्ति विद्यमानाम् एव पृथिवीं ऋङ्मन्त्रे आरोप्यते दृष्टिविधानं क्रियते दृष्टिर्विधीयते अनन्तरवाक्यं पश्य समयो जातः उत्तर एकं वाक्यं पठित्वा समापयामि विद्यमानपृथिव्यादिवस्तुदृष्टीनामेव ऋगादिविषये क्षेपदर्शनात् विद्यमानपृथिव्यादिवस्तु पृथिव्यादिवस्तु विद्यते अनुभवे अस्ति तादृशविद्यमानानां दृष्टिः दृष्टि इत्युक्ते भावना दृष्टीनामेव विद्यमानपृथिव्यादीनामेव दृष्टिः अत्र ऋगादिविषये क्षेपः इत्युक्ते आरोपः ऋगादिविषये क्षेपदर्शना तस्मात् तत्सामान्यात् अत्रापि विद्यमानस्यैव आरोपः इति उच्यते अस्य अर्थं किञ्चित् विस्तरेण श्वो वक्ष्यामि समयो जातः ओम समय आयतल्ल ओम शांति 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 ನಮಸ್ಕಾರ ಆಯ್ತು ಓಂ ಅಂದ್ರೆ ಸ್ವಾಮೀಜಿ ನಿನ್ನ ವರ್ಡ್ ಫೈಲ್ ಸಲ್ಲಿಸಿ ಮೇಲ್ ಮಾಡಿ